ऋषय ऊचुः कथं संकल्पसिद्धिः स्यात् वेदव्यासकलौ युगे धर्मार्थकाममोक्षाणां साधनां किमुदाहृतम्। व्यास उवाच शृण्वन्तु ऋषयः सर्वे शीघ्रं संकल्पसाधनं सकृदुच्चारमात्रेण भोगमोक्षप्रदायकम्। गौरीशृङ्गे हिमवतः कल्पवृक्षोपशोभितं दीप्ते दिव्यमहारत्न हेममण्डपमध्यगम्। रत्नसिंहासनासीनं प्रसन्नं परमेश्वरं मन्दस्मितमुखाम्भोजं शङ्करं प्राह पार्वती। श्रीदेव्युवाच देवदेव महादेव लोकशङ्कर शङ्कर मन्त्रजालानि सर्वाणि यन्त्रजालानि कृत्स्नसः तन्त्रजालान्यनेकानि मया त्वत्तः वै इदानीं द्रष्टुमिच्छामि विशेषेणे महीतलम् इच्छुधीरतमाकर्ण्य पार्वत्या परमेश्वरः करेण्यामृज्य सन्तोषात् पार्वतीं प्रत्यभाषत मयेदानीं त्वया सार्धं वृषमारुह्य गम्यते। इत्युक्त्या वृषमारुह्य पार्वत्या सह शङ्करः मयौ भूमण्डलं द्रष्टुं गौर्या चित्राणि दर्शयन्। क्वचित् विन्ध्याचलप्रान्ते महारण्ये सुदुर्गमे तत्र व्याहन्तु मायान्तं भिल्लं परशुधारिणम्। वध्यमानं महाव्याघ्रं नखदंष्ट्राभिरावृतम् अतीव चित्रचारित्र्यं वज्रकाय समायुतम्। अप्रयत्नमनायास मखिन्नं सुखमास्तितं पलायन्तं मृगं पश्चाद्व्याघ्रो भीत्या पलायितः। एतदाश्चर्यमालोक्य पार्वती प्राह शङ्करम् पार्वती प्राह शङ्करम्। श्रीपार्वत्युवाच किमाश्चर्यं किमाश्चर्यमग्रे शम्भो निरीक्ष्यताम्। इत्युक्तः स ततः शम्भुर्दृष्ट्वा प्राह पुराणवित्। श्रीशङ्कर उवाच गौरी वक्ष्यामि ते चित्रमवाज्ञानसगोचरम् अदृष्टपूर्वमस्माभिर्नास्ति किञ्चिन्न कुत्रचित्। मया सम्यक् समासेन वक्ष्यते शृणु पार्वती अयां दूरश्रवा नाम बिल्लः परमधार्मिकः। समित्कुशप्रसूनानि कन्दमूलफलाधिकम् प्रत्यहं विपिनं गत्वा समादाय प्रयासतः। प्रिये पूर्वं मुनीन्द्रेभ्यः प्रयच्छति न वाञ्छति तेऽपि तस्मिन्नपि दयां कुर्वते सर्वमौनिनः। दलादनो महायोगी वसन्नेव निजाश्रमे कदाचिदस्मरत्सिद्धं दत्तात्रेयं दिगम्बरम्। दत्तात्रेयस्मर्तृगामी चेतिहासं परीक्षितुम् तत्क्षणात् सोऽपि योगीन्द्रो दत्तात्रेयः समुत्थितः।
तं दृष्ट्याश्चर्यतोषाभ्यां दलादानमहामुनि सम्प्रूज्याग्ने निषीदन्तं दत्तात्रेयमुवाच तम् मयोपहुता सम्प्राप्तो दत्तात्रेयमहामुने स्मर्तृगामी त्वमित्येतत् किं वदन्तीं परीक्षितुम् मयाद्य संस्कृतोऽस्ति त्वमपराधं क्षमस्व मे दत्तात्रेयो मुनिं प्राह मम प्रकृतिरीदृशी अभाक्या वा सुभाक्या वा यस्मरेन्नामन्यधीः तदानीं तमुपागम्य ददामि तदभीप्सितम् दत्तात्रेयो मुनिं प्राह दलादमुनीश्वरम् यदिष्टं तद्वृणीष्वत्वं यत्प्रास्तोऽहं त्वया स्मृतः दत्तात्रेयं मुनिं प्राह मया किमपि नोच्यते त्वच्चिते यस्थितं तन्मे प्रयच्छ मुनिपुङ्गव श्रीदत्तात्रेय उवाच मामस्त्रिवज्रकवचं गृहाणेत्यवदन्मुनिं तदेत्यङ्गीकृतवते दलादमुनये मुनिः स्ववज्रकवचं प्राहि ऋषिचन्दपुरःसरम् न्यासं ध्यानं फलं तत्र प्रयोजनमशेषता अस्य श्रीदत्तात्रेय वज्रकवचस्तोत्रमन्त्रस्य किरातरूपी महारुद्रऋषिः अनुष्टुप् छन्दः श्रीदत्तात्रेयो देवता द्रां बीजम् आं स्थिक्तिः क्रौं कीलकम् ॐ आत्मने नमः ॐ द्रीं मनसे नमः ॐ आं द्रीं श्रीं सौः ॐ क्लां क्लीं क्लूं क्लैं क्लौं क्लः श्रीदत्तात्रेय प्रसाद सिद्ध्यर्थे जपे विनियोगः करन्यासः ॐ द्रां अंगुष्ठाभ्यां नमः ॐ द्रीं तर्जनीभ्यां नमः ॐ द्रूं मध्यमाभ्यां नमः ॐ दैं अनामिकाभ्यां नमः ॐ द्रौं कनिष्ठकाभ्यां नमः ॐ द्रः करतलकरपृष्ठाभ्यां नमः हृदयन्यासः ॐ द्रां हृदयाय नमः ॐ द्रीं शिरसे स्वाहा ॐ द्रूं स्थिखाय वैषट् ॐ द्रैं कवचाय हुम् ॐ द्रौं नेत्राय यामौषट् ॐ द्रः अस्त्राय फट् ॐ भूर्भुवस्वरोमिति इति दिग्बन्धः।